मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रद स्थिरामनो महाकायः सर्वकर्मविरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकर वैरात्मज कुजौ भौमो भूतिदो भूमिनन्दनः। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पा।